प्रह्लादकृतं श्रीहर्यष्टकं हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः। स गया सेतु स काशी स च पुष्करं जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम्। वाराणस्यां कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतं तेन येनोक्तं हरिरित्यक्षरद्वयम्। पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषाणि हरिरित्यक्षरद्वयम्। गवां कोटिसहस्राणि हेमकन्यासहस्रकं दत्तं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्। ऋग्वेदोऽर्थियजुर्वेदः सामवेदोऽप्यथर्वणः अधीतस्तेन येनोक्तं हरिरित्यक्षरद्वयम्। अश्वमेधैर्महायज्ञैर्नरमेधैस्तथैव च इष्टं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्। प्राणः प्रयाणपाथेयं संसारव्याधिनाशनं दुःख्यात्यन्तपरित्राणां हरिरित्यक्षरद्वयम्। बद्धः परिकरस्तेन मोक्षाय गमनं प्रति सकृच्चारितं येन हरिरित्यक्षरद्वयम्। हर्यष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिः श्रियावहम्। हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः। स गया सेतु स काशी स च पुष्करं जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम्। वाराणस्यां कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतं तेन येनोक्तं हरिरित्यक्षरद्वयम्। पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषाणि हरिरित्यक्षरद्वयम्। गवां कोटिसहस्राणि हेमकन्यासहस्रकं दत्तं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्। ऋग्वेदोऽर्थियजुर्वेदः सामवेदोऽप्यथर्वणः अधीतस्तेन येनोक्तं हरिरित्यक्षरद्वयम्। अश्वमेधैर्महायज्ञैर्नरमेधैस्तथैव च इष्टं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्। प्राणः प्रयाणपाथेयं संसारव्याधिनाशनं दुःख्यात्यन्तपरित्राणां हरिरित्यक्षरद्वयम्। बद्धः परिकरस्तेन मोक्षाय गमनं प्रति सकृच्चारितं येन हरिरित्यक्षरद्वयम्। हर्यष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिः श्रियावहम्। हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः। स गया सेतु स काशी स च पुष्करं जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम्। वाराणस्यां कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतं तेन येनोक्तं हरिरित्यक्षरद्वयम्। पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषाणि हरिरित्यक्षरद्वयम्। गवां कोटिसहस्राणि हेमकन्यासहस्रकं दत्तं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्।
ऋग्वेदोऽर्थयजुर्वेदः सामवेदोऽप्यथर्वणः अधीतस्तेन येनोक्तं हरिरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैर्नरमेधैस्तथैव च इष्टं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम् प्राणः प्रयाणपाथेयं संसारव्याधिनाशनं दुःख्यात्यन्तपरित्राणां हरिरित्यक्षरद्वयम् बद्धः परिकरस्तेन मोक्षाय गमनं प्रति सकृच्चारितं येन हरिरित्यक्षरद्वयम् हर्यष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिः श्रियावहम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गंगा स गया सेतुः स काशी स च पुष्करम् जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम् वाराणस्यां कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतं तेन येनोक्तं हरिरित्यक्षरद्वयम् पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषाणि हरिरित्यक्षरद्वयम् गवां कोटिसहस्राणि हेमकन्यासहस्रकं दत्तं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम् ऋग्वेदोऽर्थयजुर्वेदः सामवेदोऽप्यथर्वणः अधीतस्तेन येनोक्तं हरिरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैर्नरमेधैस्तथैव च इष्टं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम् प्राणः प्रयाणपाथेयं संसारव्याधिनाशनं दुःख्यात्यन्तपरित्राणां हरिरित्यक्षरद्वयम् बद्धः परिकरस्तेन मोक्षाय गमनं प्रति सकृच्चारितं येन हरिरित्यक्षरद्वयम् हर्यष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिः श्रियावहम् प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णु परमं पदम् इति प्रह्लादकृतं श्रीहर्यष्टकं सम्पूर्णम्।